तृतीयोऽध्यायः आर्यास्तुति। वैशम्पायन उवाच आर्यास्तवं प्रवक्ष्यामि यदोक्तं ऋषिभिः पुरा नारायणीं नमस्यामि देवीं त्रिभुवनेश्वरीं। त्वं हि सिद्धिद्रुतिकीर्तिः श्रीर्विद्या सन्निधिर्मतिः सन्ध्या रात्रिः प्रभानिद्रा कालरात्रिस्तथैव च। आर्या कात्यायनी देवी कौशिकी ब्रह्मचारिणी जननी सिद्धसेनस्य उग्रचारी महाबला जया च विजया चैव पुष्टिस्तुष्टिक्षमादया। ज्येष्ठायमस्य भगिनी नीलकोशेय वासिनी बहुरूपा विरूपा च अनेकविधिचारिणी विरूपाक्षी विशालाक्षी भक्तानां परिरक्षिणी पर्वताग्नेषु घोरेषु नदीषु च गुहासु च वासस्ते च महादेवी वनेषु पवनेषु च। शबरे बर्बरैश्चैव पुलिन्दैश्च सुपूजिता मयूरपिच्छध्वजनी लोकान् क्रमसि सर्वशः कुक्कुटैश्च गलैर्मेषैः सिंहैर्व्याघ्रैः समाकुला घण्टानिनादबहुला विन्ध्यवासिन्यभिश्रुता त्रिशूलपट्टिशधरा सूर्यचन्द्रपताकिनी नवमी कृष्णपक्षस्य शुक्लस्यैकादशी तथा भगिनी बलदेवस्य रजनी कलहप्रिया आवासः सर्वभूतानां निष्ठा च परमागतिः नन्दगोपसुता चैव देवानां विजयावः क्षीरवासा सुवासाश्च रौद्री सन्ध्याचरिणीशा प्रकीर्णकेशे मृत्युश्च सुरामांस बलिप्रिया लक्ष्मीरलक्ष्मीरूपेण दानवानां वधाय च सावित्री चापि देवानां माता भूतगणस्य च कन्यानां ब्रह्मचर्यं त्वं सौभाग्यं प्रमदासु च अन्तर्वेदी च यज्ञानां ऋत्विजां चैव दक्षिणा कर्षकानां च सीतेति भूतानां धरणीति च सिद्धिः सा यान्त्रिकानां च वेला त्वं सागरस्य च यक्षाणां प्रथमा यक्षी नागानां सुरसेति च ब्रह्मवादिन्यदो दीक्षा शोभा च परमा तथा ज्योतिषां त्वं प्रभादेवी नक्षत्राणां च रोहिणी राजद्वारेषु तीर्थेषु नदीनां संगमेषु च पूर्णा च पूर्णिमा चन्द्रे कृत्तिवासा इति स्मृता सरस्वती च वाल्मीके स्मृतिर्द्वैपायने तथा ऋषीणां धर्मबुद्धिस्तु देवानां मानसी तथा सुरादेवीति भूतेषु स्तूयसे त्वं स्वकर्मभिः इन्द्रस्य चारुदृष्टिस्त्वं सहस्रनयनेति च तापसानां च देवी त्वम् अरणी चाग्निहोत्रिणां क्षुधा च सर्वभूतानां स्मृतिस्त्वं दैवतेषु च स्वाहा तुक्तिर्धृतिर्मेधा वसूनां त्वं वसुमती आशा त्वं मानुषाणां च पुष्टिश्च कृतकर्मणां दिशश्च विदिशश्चैव तदा ह्यग्निशिखा प्रभा शुकिनी पूतना त्वं च रेवती च सुधारुणा निद्रापि सर्वभूतानां मोहिनी क्षत्रिया तदा विद्यानां ब्रह्मविद्या त्वम् ओङ्कारो षट्तदा नारीणां पार्वतीं च त्वां पौराणीं ऋषयो विदुः अरुन्धती च सात्वीनां प्रजापतिवचो यथा पर्यायनामभिर्दैव्यैः इन्द्राणी चेति विश्रुता त्वया व्याप्तमिदं सर्वं जगत्स्थावरजङ्गमं सङ्ग्रामेषु च सर्वेषु अग्निप्रज्वलितेषु च नदीतीरेषु चौरेषु कान्तारेषु भयेषु च प्रवासे राजबन्धेषु शत्रूणां च प्रमर्दने प्राणात्ययेषु सर्वेषु त्वं हि रक्षा न संशयः त्वयि मे हृदयं देवि त्वयि चित्तं मनस्त्वयि रक्ष मां सर्वपापेभ्यः प्रसादं कर्तुमर्हसि इमं यस्सु स्तवं दिव्यम् इति व्यासप्रकल्पितं यः पठेत् प्रातरुत्थाय शुचिप्रयतमानसः त्रिभिर्मासे काङ्क्षितं च फलं वै सम्प्रयच्छसि षड्भिर्मासैर्वरिष्ठं तु वरमेकं प्रयच्छसि अर्चितातु त्रिभिर्मासे दिव्यं चक्षु प्रयच्छसि संवत्सरेण सिद्धिं तु यथाकमं प्रयच्छसि सत्यं ब्रह्म च दिव्यं च द्वैपायन वचो यथा ऋणां बन्धं वदं घोरं पुत्रनाशं धनक्षयं व्याधिमृत्युभयं चैव पूजिता शमयिष्यसि भविष्यसि महाभागे वरदा कामरूपिणी मोहयित्वा च तं कंसम् एका त्वं भोक्षसे जगतु अहमाप्यात्मनो वृत्तिं विदास्ये गोषु गोपवत् स वृद्ध्यत्तमहं चैव करिष्ये कंसगोपताम् एवं तां स समादिश्य गतोऽन्तर्धानमीश्वरः सः चापि तं नमस्कृत्य तदा स्थिति च निश्चिता यश्चैतत्पठते स्तोत्रं शृणुयाद्वाप्यभीक्षशः सर्वार्थसिद्धिं लभते नरो नास्त्यत्र संशयः। जय जय श्रीमन्महाभारते किल भागे हरिवंशे विष्णुपर्वणि स्वप्नगर्भविधाने आर्यास्तुतो तृतीयोऽध्यायः। हरये नमः गोपालकृष्ण भगवाనికి జై। ఏ మానవుడైతే ఈ ఆర్యాస్తుతిని ప్రొద్దున లేవగానే గొప్పనైనటువంటి మనస్సుతో 3 నెలలు పఠిస్తాడో దేనినైతే కోరి దీన్ని పఠిస్తాడో ఆ కోరికను పొందుతాడు అని చెప్తున్నాడు. 3 నెలలు పఠించాలి ప్రతిరోజు కూడా. ఈ ఆర్యాస్తుతిని పఠించడం వల్ల వాడు అనుకున్న మనసులోని కోరికలన్నీ కూడా నెరవేరుతాయి.
6 నెలల్లో ఇంకా ఉత్తమమైనటువంటి వరము, 3 నెలల్లో దివ్య దృష్టి కూడా కలుగుతుంది అని చెప్పి చెప్తున్నారు. 1 సంవత్సరం దీన్ని రోజు పఠిస్తే ఇచ్ఛానుసారంగా సిద్ధిని పొందుతారు అని చెప్పి ఆర్యస్తుతిని చెప్పడం జరిగింది. మహామాయకు సంబంధించినటువంటి ఆర్యస్తుతి. జగదంబార్పణమస్తు. గోపాలకృష్ణ భగవానికి జయ.